हनुमते च नमस्तीक्ष्णेशवे च इथने च नमस्वाजिधाय च सुधन्वने च नमस्रुत्याय च पथ्याय च नमः काट्याय च नीप्याय च नमः सूत्याय च सरस्याय च नमो नाद्याय च वैशन्ताय च नमः कूप्याय च वट्याय च नमो वर्ष्याय च नमो मेघ्याय च नमः ईध्र्याय च रप्याय च नमो वात्याय च रेश्म्याय च नमो वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमः साम्राय च अरुणाय च नमः शृङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमस्तीर्थ्याय च कूल्याय च नमः पार्याय च वार्याय च नमः प्रतरणाय चोत्तरणाय च नमः आधार्याय च लाद्याय च नमः सष्व्याय च फेन्याय च प्रवात्याय च नमः इरण्याय च प्रपथ्याय च नमः किकोथिलाय च क्षेणाय च नमः कपर्दिने च पुलस्तये च नमो गोष्ठ्याय च गृह्याय च नमः कल्प्याय च गेह्याय च नमः काट्याय च गह्वरेष्ठाय च नमो हृदयाय च नवेष्ट्याय च नमः पागुणसव्याय च रजस्याय च नमः षष्ट्याय च हरित्याय च नमो लोप्याय च लोप्याय च नमः ऊर्व्याय च सूर्म्याय च नमः पर्ण्याय च पर्णशित्याय च नमोपगुरमाणाय च दिक्षते च प्रख्यते च नमो वक्किरिकेभ्यो देवानागो हृदयेभ्यो नमो विक्षीणकेभ्यो नमो विचिन्वत्के शान्तिः संहस्य काले भुवनस्य मध्ये नागस्य पृष्ठे महतो महीयान् शुक्रेण द्योतीपुंसि समनुप्रविष्टः प्रजापतिश्चरति गर्भे अन्तः यस्मिन्निदगुं सञ्च विजयति सर्वं यस्मिन् देवा अधिविश्वे निषेदुः तदेव भूतं तदुभव्यमा इदं तदक्षरे परमे व्योमन् येनामृतं खञ्च दिवं महीं च येनादित्यस्तपति तेजसा भ्राजसा च यमन्तः समुद्रे कवयो वयन्ति यदक्षरे परमे प्रजाः यतः प्रसूता जगतः प्रसूतीतो येन जीवान् यजसर्ज भूम्याम् यदोषधीभिः पुरुषान् पशूकुश्च विवेशभूतानि चराचराणि अतः परन्नान्यदणीयसगुं हि परात् परञ्जन्महतो महान्तम् यदेकमव्यक्तमनन्तरूपं विश्वं पुराणं तमसः परस्तात् तदेवर्तन्तदु सत्यमाहुस्तदेव ब्रह्म परम् वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतगमनाय नमो मनोन्मनाय नमः अघोरेभ्यो खघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते रुद्ररूपेभ्यः तत्पुरुषाय विद्महे देवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणाधिपतिर्ब्रह्मा अस्तु सदा शिवोऽं यो वेदादौश्वरः प्रोक्तो वेदान्ते च प्रतिष्ठितः तस्य प्रकृतिलीनस्य यः परस्य महेश्वरः जगद्गुरु आदिशङ्कराचार्यस्वामिने नमः। आधारविन्दयोः दिव्यसुवर्णमन्त्रपुष्पाक्षतान् समर्पयामि।